हरिः ओं नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 29तमदिनम्। अत्र गतकक्ष्यायां वयं तत्र पञ्चश्लोकान् वयं दृष्टवन्तः। तत्र त्रयः श्लोकाः तत्र धर्माधर्मविषये आसन् इत्यपि वयं ज्ञातवन्तः। स्वधर्ममपि चावेक्ष्य न अर्हसि इत्युक्ते तत्र धर्मविषये अपि चिन्तनं कर्तुं नार्हसि, यतः अत्र एतादृश प्रसङ्गः तत्र क्षत्रियाणां तु विरलः वर्तते। सर्वेषाम् एतादृश धर्मयुद्धप्रसङ्गः न भवति। अतः तत्र युद्धं कुरु इति तत्र उपदेशः आदौ उच्यते। ततः परं तत्र युद्धकरणेन अथवा युद्धं यदि त्वं त्यक्ष्यसि तर्हि तत्र कीर्तिः न भवति, पुनः पापमेव भवति इति तत्र दृष्टम्। ततः परम् इदानीं पुनः चत्वारः श्लोकाः पुनः तस्मिन्नेव विषये वर्तन्ते। पुनः तान् एकवारं पठामः। द्वितीयाध्यायस्य 34तमः श्लोकः। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य चाकीर्तिः मरणादतिरिच्यते। अत्र पदच्छेदः अकीर्तिं च अपि भूतानि कथयिष्यन्ति ते अव्ययाम् सम्भावितस्य च अकीर्तिः मरणात् अतिरिच्यते। अत्र सन्धिं पश्यामश्चेत् अकीर्तिं चापि तत्र अनुस्वारसन्धिः, चापि इत्यत्र सवर्णदीर्घसन्धिः। ततः परं ते व्ययाम् इत्यत्र ते अव्ययाम् तत्र पुनः पूर्वरूपसन्धिः विसर्गस्य रेपादेशे पुनः गुणत्वे पुनः पूर्वरूपसन्धिः। ततः परं सम्भावितस्य चाकीर्तिः तत्र सवर्णदीर्घसन्धिः। अकीर्तिः मरणात् अकीर्तिर्मरणात् तत्र विसर्गस्य रेफादेशः मृदुव्यञ्जनात् परे। ततः परं मरणात् अतिरिच्यते तत्र पुनः चष्टोसन्धिः तकारस्य दकारादेशः। इदानीं पदपरिचयः। अत्र अकीर्तिम् इत्यत्र न कीर्तिः अकीर्तिः तत्पुरुषसमासः, नै तत्पुरुषसमासः। ततः परं कथयिष्यन्ति वदिष्यन्ति इति अर्थः। भूतानि इत्युक्ते तत्र शरीराणि अथवा अत्र प्रसङ्गे जनाः इति अर्थः, अन्ये जनाः इति। पुनः अव्ययाम् यस्य व्ययः न भवति तद् अव्ययम्। अत्र व्ययः अस्याः नास्ति इति अव्यया इति स्त्रीलिङ्गरूपं बहुव्रीहिसमासः। पुनः सम्भावितस्य अत्र सम्मानितस्य इति अर्थः। येन सम्माननं प्राप्तं सः सम्भावितः इति उच्यते। तस्य इति सम्भावितस्य। पुनः कीर्तिः मरणात् अतिरिच्यते। अस्तु, अत्र अतिरिच्यते इत्युक्ते तदेव उत्तमम् इति, तस्मात् उत्तमं नास्ति। वयं यदि अर्थं पश्यामः चेत् अवगम्यते तत्र। इदानीम् अन्वयः। अत्र भूतानि कथयिष्यन्ति इति प्रथमं वाक्यं। भूतानि अत्र इमे जनाः वदिष्यन्ति। किं वदिष्यन्ति इति चेत् तत्र ते अव्ययाम् अकीर्तिं चापि वदिष्यन्ति। तव अव्ययां कीर्तिम्। अत्र अव्ययां नाम यद् न परिवर्तते तादृशीम् अकीर्तिम् इत्युक्ते निरन्तरतया अकीर्तिः इति तत्र भावः। अतः अव्यया इत्यस्य
दीर्घकाला अकीर्तिः इत्यपि अत्र व्याख्याने दृश्यते। दीर्घकाला कीर्तिः, तादृशीं कीर्तिं च अन्ये जनाः, इमे जनाः वदिष्यन्ति अग्रे इति तत्र अर्थः। पुनः सम्भावितस्य च अकीर्तिः मरणात् अतिरिच्यते। यस्य कीर्तिः पूर्वमेव आसीत् तादृशः एव सम्भावितः, इत्युक्ते सम्माननं प्राप्तवान् इति सम्भावितः। तादृशस्य अकीर्तिः, अकीर्तेः मरणमेव वरम् इति अत्र this is what actually that meaning. So तादृश्याः कीर्तेः मरणमेव वरं, मरणमेव उत्तमं भवति अकीर्तेः इति तत्र तात्पर्यम्। अतः अत्र सरलः अर्थः तादृशस्य सम्भावितस्य मरणमेव श्रेयः भवति अकीर्तेः इति तत्र अर्थः भवति। अस्तु, अयं सरलः अर्थः। अत्र इदानीं किञ्चित् पश्यामश्चेत् अत्र धर्माधर्मविचारः इति कारणेन पुनः अत्र अर्जुनः क्षत्रियः अस्ति इति कारणेन च वस्तुतः अत्र क्षत्रियस्य स्वभावः अयं भवति। वस्तुतः कः इत्युक्ते क्षत्रियाः सर्वदा कीर्तिप्रियाः भवन्ति, इत्युक्ते ते कीर्तिम् इच्छन्ति। सो अयमेव तेषां स्वभावः, अथवा तदेव तेषां बलहीनमपि भवति। अतः कीर्तिप्रियाः क्षत्रियाः अकीर्तिं न इच्छन्ति। अत्र वस्तुतः अत्र अर्जुनः क्षत्रियः अस्ति इति कारणेन तं प्रेरयितुम् अत्र एतादृशम् उच्यते। भवतः कीर्तिः अपि नश्यति इति अत्र उच्यते। तादृशनाशः महान् वर्तते, यत्र मरणमपि इत्युक्ते सुखरं भवति इति तत्र उच्यते। अतः इमानि भूतानि सर्वाणि इति इमे जनाः सर्वे अपि दीर्घकालं निरन्तरतया भवतः तव अकीर्तिमेव वदिष्यन्ति इतः परम्। यदि युद्धात् पलायते चेत् भवतः तव अकीर्तिमेव ते वदिष्यन्ति निरन्तरतया। तदपि सामान्यजनस्य अकीर्तिः भवति चेत् तत्र महान् विषयः नास्ति, परन्तु यस्य पूर्वमेव कीर्तिः अस्ति, यः कीर्तिमान् वर्तते, तादृशस्य कीर्तिमतः कीर्तिः तद् मरणात् अतिरिच्यते, इत्युक्ते मरणमेव श्रेयः भवति तेषां कृते इति तत्र अर्थः। अत्र व्याख्यानं पश्यामः। अत्र अकीर्तिं चापि युद्धे भूतानि कथयिष्यन्ति ते तव अव्ययां दीर्घकालाम्, इत्युक्ते दीर्घकालम् इत्येतत् पुनः अकीर्तिः इत्यस्य विशेषणं भवति। इत्युक्ते अव्यया इत्येतत् अकीर्तेः विशेषणम्। इत्युक्ते कीदृशी अकीर्तिः इति चेत् दीर्घकालं तिष्ठति तादृशी अकीर्तिः इति तत्र भावना। पुनः अत्र सम्भावितस्य कः अर्थः? धर्मात्मा शूरः इत्येवमादिभिः गुणैः सम्भावितः सः अर्जुनः। तादृशस्य सम्भावितस्य अर्जुनस्य च अकीर्तिः मरणात् अतिरिच्यते। अतः सम्भावितस्य च अकीर्तेः मरणं वरम् इत्यर्थः अत्र उच्यते। अतः सरलः एव विषयः। Thank you all for watching this video online. If you have any questions or feedback, you can post them in the comment section below. If you are interested, you can also join these live sessions using the link given in the description. If you like, you can also share this video with others and subscribe to this channel. धन्यवादः। वयं पुनः मिलिष्यामः।